श्रीगुरुभ्यो नमः। ननु अनेकात्मकं ब्रह्म यथा वृक्षः अनेकशाखः एवं अनेकशक्तिप्रवृत्तियुक्तं ब्रह्म अतः एकत्वं नानात्वं च उभयमपि सत्यमेव इति एकः पूर्वपक्षः आरभ्यते। ननु अनेकात्मकं ब्रह्म इति अनेकात्मकं ब्रह्म इत्यस्य प्रतिज्ञावाक्यस्य न केवलम् एकात्मकम् अपितु अनेकात्मकमपि इत्यर्थः। न केवलम् एकात्मकं ब्रह्म अपितु अनेकात्मकमपि। तर्हि एकात्मकत्वम् अनेकात्मकत्वम् उभयं विरुद्धं किल इति चेत् न विरुद्धमिति उपपाद्यते। यथा वृक्षः अनेकशाखः एवम् अनेकशक्तिप्रवृत्तियुक्तं ब्रह्म अतः एकत्वं नानात्वं च उभयमपि सत्यमेव। यथा वृक्ष इत्येकत्वं शाखा इति च नानात्वं। यथा च समुद्रात्मना एकत्वं फेनतरङ्गाद्यात्मना नानात्वं। यथा च मृदात्मना एकत्वं घटशरावाद्यात्मना नानात्वम्। एवम् एतादृशैः लोकदृष्टान्तैः एकत्वनानात्वयोरुभयोरपि अवच्छेदकभेदेन एकत्र स्थितिसम्भवात् ब्रह्मणः उभयात्मकत्वमस्तु, एकात्मकत्वम् अनेकात्मकत्वं च अस्तु इति। अत्र अयं पूर्वपक्षः इदानीं निराकर्तव्यः। यद्यपि सिद्धान्तिनां पक्षेपि ब्रह्मणः सर्वात्मकत्वमस्ति, परन्तु तत् वास्तविकं न आरोपितम् इति स्थितम्। अयं भेदाभेदवादी पूर्वपक्षं करोति, उत्थापयति। सर्वात्मकत्वमपि सत्यमेव एष्टव्यम्, एकात्मकत्वमपि तथैव। अनयोर्विरोधश्च रूपभेदेन परिहर्तुं शक्यते। यथा वृक्षे वृक्षत्वेन शाखात्वेन च एकत्वनानात्वव्यवहारौ तत्र वृक्षत्वं शाखात्वम् इति समानाधिकरणधर्मद्वयम् इति विवक्षा वर्तते। नैयायिकास्तु नाङ्गीकुर्युः, परन्तु यदा अवयवावयविनोः अभेदः अङ्गीक्रियते तर्हि क्लेशो नास्ति। वृक्षे वृक्षत्वं वर्तते, शाखात्वं च वर्तते इति। तत्र शाखात्वेन रूपेण वृक्षस्य अनेकत्वं, वृक्षत्वेन एकत्वम् इति द्वयमपि वास्तवमेव। तथा अन्ये च दृष्टान्ताः एवं योजयितुं शक्यन्ते। तथा ब्रह्मण्यपि अनेकात्मकत्वम् अर्थात् सर्वात्मकत्वम् इत्येव। सर्वात्मकत्वं जगदुपादानप्रयुक्तमेव। जगदुपादानत्वं स्वीक्रियतां, जगदुपादानत्वप्रयुक्तमेव ब्रह्मणः सर्वात्मकत्वं वक्तव्यं, तदपि वास्तविकमेव वक्तव्यं। एकात्मकत्वं च वक्तव्यं, श्रुतिसिद्धम्, एकमेव अद्वितीयम् इत्यादि श्रुतिसिद्धं तदपि वक्तव्यं, तदपि वास्तविकं वक्तव्यम् इति उभयोरपि वास्तविकत्वमस्तु इति एकः पूर्वपक्षः आरभ्यते। अस्य पूर्वपक्षस्य अत्र का प्रसक्तिः? अस्य खण्डनं उद्भावनं कृत्वा खण्डनं किमर्थं कर्तव्यम् इति चेत् सामान्यतः किं भाति, मिथ्यात्ववादः आरब्धः, तर्हि मिथ्यात्ववादस्तु दृढीकर्तव्यः। तदर्थं मिथ्यात्ववादप्रतिपक्षतया यद्यत् मतं प्रतीयते तत्सर्वं खण्डनीयं। तर्हि तदर्थम् अयं पूर्वपक्षः आरभ्यते इति तावन्मात्रमिति भाति। परन्तु तावन्मात्रं न, तदपि सम्यक्, परन्तु तावन्मात्रं न। कश्चिदंशः अधिकः ज्ञातव्यः। पूर्वस्मिन् अधिकरणे भोक्त्रापत्त्यधिकरणे काचन आपत्तिः दत्ता पूर्वपक्षिणा। तस्याः आपत्तेः परिहाराय स्याल्लोकवत् इति परिहारः अभिहितः। लोके यथा समुद्रात्मना एकत्वेपि फेनतरङ्गयोः फेनत्वेन तरङ्गत्वेन च भेदो वर्तते एव, तद्वदेव ब्रह्मात्मना एकत्वेपि भोक्तृभोग्ययोः भोक्तृत्वेन भोग्यत्वेन च भेदो वर्तते इति भोक्तृभोग्य अविभागापत्तिस्तु न भवति इति यः परिहारः अभिहितः, स परिहारः वास्तविकपरिहारो न,
किन्तु वास्तविकपरिहारस्तु मिथ्यात्ववादमादाय आदाय चिन्तनीयः इत्येतदर्थम् इदम् आरम्भणाधिकरणम् आरभ्यते इति उक्तमासीत्। तदानीं प्रष्टव्यं किमर्थं तद् वास्तविकं समाधानं न इति। सम्यगेव, तदपि समाधानं सम्यगेव, इदमपि समाधानम् अधिकमस्तु, परन्तु तत् समाधानं पर्याप्तं न इति कुतः उच्यते इत्युक्ते एतदर्थम् उच्यते। यदि मिथ्यात्ववादः न अवतार्यते, यदि मिथ्यात्ववादः न उद्घाट्येत, तर्हि भोक्त्रापत्त्यधिकरणे उक्तं यत् समाधानं तत् इत्थमपि योजयितुं शक्येत। इत्थमपि इत्युक्ते ब्रह्मणः उभयात्मकत्वपक्षेपि योजयितुं शक्येत। सम्यक् ज्ञातव्यं, ब्रह्मणः उभयात्मकत्वपक्षेपि एकात्मकत्वमपि सत्यम् अनेकात्मकत्वमपि सत्यम् इति पक्षे अपि पूर्वाधिकरणे उक्तं समाधानं योजयितुं शक्येत। एवञ्च तत् योजयितुं शक्येत इत्येव न, तथैव तत् समाधानं योजनीयम् इत्यपि कस्यचित् भ्रान्तिः स्यात्। अतः तथा नास्ति, एकात्मकत्वमेव पारमार्थिकम् अनेकात्मकत्वं तु काल्पनिकम् इत्युक्त्वा एव तत् समाधानं योजनीयम्। इदानीं दोषो नास्ति। एवञ्च पूर्वाधिकरणे उक्तं समाधानं सम्यक् न इति न, परन्तु तत् समाधानं केनाभिप्रायेण योजनीयम् इत्युक्ते एकात्मकत्वमेव सत्यम् अनेकात्मकत्वं मिथ्या इत्यभिप्रायेण योजनीयं, न तु उभयमपि सत्यम् इत्यभिप्रायेण। एतस्य निष्कर्षस्य सम्पादनाय इदानीम् आरम्भणाधिकरणे जगन्मिथ्यात्ववादः समर्थ्यते इति अयं विषयः ज्ञातव्यः। इदानीम् अग्रे विचारक्रमस्तु अत्यन्तं सुलभः। अत्र अस्माकं अत्यन्तं नूतनं किमपि नास्ति, यतोहि अयं सर्वोपि विचारः प्रकरणग्रन्थेषु वा अन्यत्र वादग्रन्थेषु वा प्रसिद्ध एव विषयः। भाष्यकारैः अत्रैव उच्यते, एतावन् मिथ्यात्वविचारः भाष्ये कुत्र अस्ति इत्युक्ते अत्रैव अस्ति, अन्यत्रापि प्रसङ्गादस्ति। इतः परं जगन्मिथ्यात्वविचारे अनेकाः कोटयः उच्यन्ते। एवम् अयं पूर्वपक्षः इदानीम् आनीतः। भेदाभेदवादिनां पूर्वपक्षः अयं। यथा वृक्षः इत्येकत्वं, शाखा इति नानात्वं, यथा च समुद्रात्मना एकत्वं, फेनतरङ्गाद्यात्मना नानात्वं, यथा च मृदात्मना एकत्वं, घटशरावाद्यात्मना नानात्वं, एवमेव अत्राप्यस्तु इति। ब्रह्मात्मना एकत्वं, प्रपञ्चात्मना अनेकत्वम् इति अभिप्रायः। तत्र एकत्वांशेन ज्ञानात् मोक्षव्यवहारः सेत्स्यति, नानात्वांशेन तु कर्मकाण्डाश्रयौ लौकिकवैदिकव्यवहारौ सेत्स्यते इत्युक्ते एवम् उभयात्मकत्वकल्पनस्य किं प्रयोजनं, गौरवं खलु इत्युक्ते न गौरवं, तस्य श्रुतार्थापत्तिरेव प्रमाणं तथा कल्पने। यतोहि श्रुतौ मोक्षव्यवहारः कर्मकाण्डव्यवहारः एतद्वयं दृश्यते। मोक्षव्यवहारः सिद्ध्यति, तत्र एकत्वांशेन ज्ञानात् मोक्षव्यवहारः सिद्ध्यति। मोक्षव्यवहारः इत्यस्य कोऽर्थः इत्युक्ते मोक्षकारणं प्रतिपादयन्त्यः श्रुतयः भवन्ति किल, तासां श्रुतीनां प्रामाण्यं सेत्स्यति इत्यर्थः। तमेव एकं जानथ अन्या वाचो विमुञ्चथा अमृतस्यैष सेतुः इत्यादि वाक्यानि बहूनि भवन्ति किल। तमेव एकं जानथ इत्यादि एकत्वांशेन एकस्य कस्यचित् ज्ञानेन मोक्षो भवति इत्येवं ख्यापयन्तीनां श्रुतीनां प्रामाण्यं सिद्ध्यति। कुतः एकत्वांशः वास्तविक एव अस्ति। एकत्वेन रूपेण ज्ञानम् अथवा एकत्वेन रूपेण ज्ञानम् इत्यपि मास्तु, एकस्य ज्ञानम्, एकमात्रस्य ज्ञानं, तेन मोक्षो भवति इति। एकत्वांशेन ज्ञानात् मोक्षव्यवहारः सेत्स्यति। मोक्षं प्रति ऐक्यज्ञानस्य कारणत्वं श्रुत्या यदुच्यते तत् सिद्ध्यति। न केवलं तत्, नानात्वांशेन तु कर्मकाण्डाश्रयौ लौकिकवैदिकव्यवहारौ, सांसारिकव्यवहाराः सर्वेपि नानात्वांशमाश्रित्य प्रवर्तन्ते।
लौकिको वा वैदिको वा तस्य सर्वस्यापि प्रामाण्यं नानात्वांशमादाय सिद्ध्यति। एवञ्च उभयं वास्तविकम् इत्युच्यमाने श्रुतेः श्रुतीनां सर्वासामपि एकविधं प्रामाण्यं निरूपयितुं शक्यते। भवता तु व्यावहारिकतत्त्वप्रतिपादकश्रुतीनां तथा प्रामाण्यं निरूपयितुं न शक्यते इति क्लेशो वर्तते। अस्माकमयं क्लेशो नास्ति इति भेदाभेदवादिनाम् आशयः। एवञ्च मृदादिदृष्टान्ताः अनुरूपा भविष्यन्ति। मृदादिदृष्टान्ताः अपि परिणामस्थलमादाय प्रदर्शिताः। इदं मया ह्यः एव उक्तं, तत् अत्र आक्षिप्यते। मृदादिदृष्टान्ताः परिणाम स्थलम् उदाहृतमस्ति, अत्र मिथ्यात्ववादस्य अनुगुणं नास्ति। अतः मृदादिदृष्टान्ताः अस्मत्पक्षे अनुकूलाः भवन्ति इति अयं पूर्वपक्षी वदति। यतोहि मृदात्मना एकत्वं घटशरावाद्यात्मना नानात्वं, तत्र मृदात्मना ज्ञानेन सर्वं मृण्मयं विज्ञातं भवति। तद्वत् एकत्वेन एकात्मना यदा ज्ञानं भवति ब्रह्मणः, एकत्वेन ज्ञानम् इत्येव अस्तु, एकत्वेन ज्ञानम् एकत्वांशमादाय यद् एकमात्रस्य ज्ञानं तद् मोक्षस्य कारणम् इति श्रुतेरभिप्रायः इति सम्यक् योजयितुं शक्यते इति पूर्वपक्षः समाप्तः। खण्डयति नैवं स्यात् मृत्तिकेत्येव सत्यम् इति प्रकृतिमात्रस्य दृष्टान्ते सत्यत्वावधारणात्। भवदीयं मतं श्रुत्या विवक्षितम् इति वक्तुं न शक्यते, यतोहि उभयं सत्यम् इति अभिप्रायः अत्र न प्रतीयते। यतः मृत्तिकेत्येव सत्यम् इति दृष्टान्ते प्रकृतिमात्रस्य सत्यत्वम् अवधार्यते। एव शब्देन अवधारणं कृत्वा श्रुत्या उच्यते। मृत्तिका सत्यम् इत्येतावत् इति एव श्रुतिः यदि स्यात् तर्हि तदपि सत्यम् इदमपि सत्यम् इति कल्पयितुं शक्यमासीत्। परन्तु मृत्तिकेत्येव सत्यम् इति अवधारणपूर्वकं श्रुतेः दर्शनात् प्रकृतिमात्रस्य दृष्टान्ते सत्यत्वं, प्रकृतिमात्रं सत्यं, कारणमात्रं सत्यम् इति ज्ञायते। तस्मात् अनेकात्मकत्वम् एकात्मकत्वं च सत्यम् इति कल्पयितुं न शक्यते। वाचारम्भणशब्देन च विकारजातस्य अनृतत्वाभिधानात्, तदपि विकारजातम् अनृतम् इत्यपि उच्यते, मिथ्या इति वाचारम्भणशब्देन सूच्यते। दार्ष्टान्तिकेऽपि ऐतदात्म्यमिदं सर्वं तत् सत्यम् इति परमकारणस्य एकस्य सत्यत्वावधारणात्। इदं सर्वं तत्त्वमसि इत्युपदेशाय खलु षष्ठाध्यायः प्रवृत्तः। तत्र उपसंहारे दार्ष्टान्तिकम्, अस्य दृष्टान्तस्य दार्ष्टान्तिकं किमस्ति? आत्मैव। तत्र ऐतदात्म्यमिदं सर्वं तत् सत्यम् इति उच्यते। इदं सर्वं यदात्मकं तदात्मकत्वं सत्यमिति नोक्तं, तत् सत्यमित्येव उक्तं। यदात्मकम् इदं सर्वं, तत्र इदं सर्वं सत्यमिति नोक्तं, तत् सत्यमित्युक्तं। यदात्मकम् इदं सर्वं ब्रह्मात्मकम् इदं सर्वं तत् सत्यं, ब्रह्म सत्यम् इत्येव उक्तं, न तु इदं सर्वं सत्यम् इति च परमकारणस्य एव एकस्य सत्यत्वावधारणात्। स आत्मा तत्त्वमसि श्वेतकेतो इति च शारीरस्य ब्रह्मभावोपदेशात्। शारीरस्यैव जीवस्य ब्रह्मभावः उपदिश्यते। सोऽपि उपदेशः यदि योजनीयः तर्हि विशेषणांशस्य परित्यागः कर्तव्यः। तत्त्वमसि इत्यत्र इदं प्रसिद्धं। विशेषणांशस्य परित्यागः एवमेव कथं कर्तुं शक्यते इत्युक्ते विशेषणांशस्य मिथ्यात्वे निर्णीते सत्येव तत् शक्यते। तत्पदार्थे त्वंपदार्थे च चैतन्यांशः विशेष्यः। विशेषणांशः यः वर्तते संसारसम्बन्धित्वं, संसारनियामकत्वं, संसारित्वम् इत्यादयः ये अंशाः, तेषां परित्यागपूर्वकं चिन्मात्रस्य उपस्थापनं कर्तव्यं चेत् परित्यागः नाम कोऽर्थः? पदार्थोपस्थित्या अविषयीकरणमेव परित्यागः। पदार्थोपस्थितौ तस्य अविषयीकरणमेव परित्यागः। एवम् अविषयीकरणपूर्वकं पदार्थोपस्थितिः सम्पादनीया चेत् जहदजहल्लक्षणया अविषयीकरणे किं मानम् इति वक्तव्यं। शक्यार्थे एकदेशस्य विशेषणांशस्य अत्र विवक्षा नास्ति, ऐक्यश्रुतौ विवक्षा नास्ति इति खलु वक्तव्यं। विवक्षा नास्ति इति कुतः? मिथ्यात्वादेव इति वक्तव्यं। तर्हि तदर्थम् ऐक्योपदेशस्य सङ्गमनायापि जगन्मिथ्यात्वं वक्तव्यम् इति
तत्त्वमसि इति ऐक्यश्रुत्य अन्यथानुपपत्यापि जगन्मिथ्यात्वं सिद्ध्यति इति आशयः। स्वयं प्रसिद्धं ह्येतत् शारीरस्य ब्रह्मात्मत्वम् उपदिश्यते न यत्नान्तरप्रसाध्यम् इति। स्वयं प्रसिद्धं, प्रसिद्धं नाम सिद्धम् इत्यर्थः। प्रागेव सिद्धं ब्रह्मात्मत्वं, ब्रह्मात्म एकत्वं, जीवब्रह्म ऐक्यं, शारीरस्य ब्रह्मैक्यं यदुच्यते तत् यत्नेन सम्पादनीयम् ऐक्यं न, स्थितमेव ऐक्यम् उपदिश्यते। अतश्च इदं अनेन किं भवति? स्थितमेव ऐक्यम् उपदिश्यते इत्युक्ते संसारदशायामपि इदम् ऐक्यं वर्तते इत्यवगन्तव्यं। संसारदशायामपि विद्यमानमेव ऐक्यम् अत्र प्राप्तव्यत्वेन उपदिश्यते इत्यस्य अर्थः कः? विद्यमानमेव ऐक्यं चेत् तत् प्राप्तमेव, किमर्थं प्राप्तव्यत्वेन उपदिश्यते इति वक्तव्यम्। अप्राप्तत्वभ्रमनिवृत्त्यर्थम् उच्यते इत्यस्य अर्थः कः इति चेत् इत्युक्ते तदा एव ज्ञानं तत्र साधनं भवति। अप्राप्तत्वभ्रमनिवृत्तिरेव कर्तव्या चेत् भ्रमनिवृत्त्यर्थं ज्ञानस्यैव साधनत्वम् इति लोके क्लुप्तत्वात् ज्ञानं मोक्षस्य साधनम् इति व्यवहारः उपपादयितुं शक्यते। तावन्मात्रं न, ज्ञाननिवर्त्यत्वमात्रम् अत्र उक्तं भवति, तदन्यथानुपत्यापि मिथ्यात्वं सिद्ध्यति। निवर्त्यत्वमेव अस्य उक्तम् इति। यदा इयम् अप्राप्तत्वभ्रमनिवृत्तिः यदि जायते तर्हि सकलसंसारनिवृत्तिर्भवति इति अभिप्रायः लभ्यते। तर्हि ज्ञानेन सर्वोपि संसारः अन्ततो गत्वा निवर्तते इति यदा उच्यते तदा ज्ञाननिवर्तित्वरूपं मिथ्यात्वमेव प्रतिपादितं भवति इति। अतश्च इदं शास्त्रीयं ब्रह्मात्मत्वम् अवगम्यमानं स्वाभाविकस्य शारीरात्मत्वस्य बाधकं सम्पद्यते। रज्ज्वादिबुद्धयः इव सर्पादिबुद्धीनां बाधिते च शारीरात्मत्वे तदाश्रयः समस्तस्वाभाविको व्यवहारः बाधितो भवति। यत्प्रसिद्धये नानात्वांशः अपरो ब्रह्मणः कल्प्येत इति। तर्हि बाध्यमानः अयं सर्वोपि व्यवहारः बाध्यमानः इति श्रुत्या ज्ञायते। इदानीम् एवं वर्तते, परन्तु ब्रह्मात्मैकत्वविज्ञानेन सर्वोप्ययं व्यवहारः बाध्यमानः, यत्र तस्य सर्वम् आत्मैवाभूत् इत्यादि श्रुत्या च सर्वमिदं बाध्यते इति ज्ञायते। तर्हि बाध्यमानस्य अंशस्य बाधपर्यन्तं खलु उपयोगः, न तु बाधात् परं। तर्हि तस्य वास्तविकत्वं वक्तव्यमिति नास्ति। नानात्वांशस्य वास्तविकत्वं किमर्थं कल्पनीयं? यदि तस्य बाधो न श्रूयेत, परन्तु बाधः श्रूयते इति कृत्वा नानात्वांशस्य सत्यत्वं न कल्पनीयम्। एवञ्च कल्पकं नास्ति इत्येव। नानात्वांशस्यापि वास्तविकमेव सत्यत्वं कल्पयितुं शक्यते चेत् सम्यक् खलु इति भवता पृष्टं। किं सम्यक् इति कोऽर्थः? यद्यत् प्रतीयते सर्वस्य सत्यत्वं भवति चेत् सम्यक् इति कोऽर्थः? तथा नास्ति। बाध्यमानांशस्य मिथ्यात्वम् उच्यते चेदेव सम्यक्, न तु सत्यत्वम्। अतः नानात्वांशस्य एकत्वांशसमकक्ष्यत्वं न वक्तव्यम्। एकत्वांशस्य एकत्वांशेन समकक्ष्यत्वं समानयोगक्षेमत्वं न वक्तव्यम्। दर्शयति च यत्रत्वस्य सर्वमात्मैवाभूत् तत्केनकं पश्येत् इत्यादिना ब्रह्मात्मत्वदर्शिनं प्रति समस्तस्य क्रियाकारकफललक्षणस्य व्यवहारस्य अभावं। ब्रह्मात्मत्वदर्शिनं प्रति क्रियाकारकफललक्षणस्य व्यवहारस्य अभावं दर्शयति इत्यस्ति। इत्युक्ते ब्रह्मात्मत्ववादिनं प्रति दर्शयति इत्यस्य तथार्थो न। ब्रह्मात्मत्वदर्शिनं प्रति ब्रह्मात्मत्वदर्शिनः क्रियाकारकफललक्षणः व्यवहारो नास्ति इति दर्शयति इत्येव। स च अयं व्यवहाराभावः अवस्थाविशेषनिबन्धनः अभिधीयते इति न चायं व्यवहारः अवस्थाविशेषनिबन्धनः अभिधीयते इति युक्तं वक्तुं तत्त्वमसि इति ब्रह्मात्मभावस्य अनवस्थाविशेषनिबन्धनत्वात्। किं पृष्टम्? अयम् अवस्थाविशेषे एवं भविष्यति इत्युपदेशः इति वक्तुं शक्यते वा इति। कस्यांश्चित् अवस्थायाम् इत्युक्ते मोक्षावस्थायाम् एवं भविष्यति इति अभिप्रायो वा?
स च न चायं व्यवहाराभावः अयं व्यवहाराभावः यः अस्ति सः निबद्धः अभिधीयते। एवञ्च यस्याम् अवस्थायां व्यवहाराभावः इत्युक्ते व्यवहारप्रयोजकीभूतं नानात्वं यदस्ति तस्य अभावः। व्यवहारप्रयोजकीभूतं नानात्वं यदस्ति तस्य अभावः अवस्थाविशेषे तथा अस्ति इति उच्यते वा? एवं कल्पयितुं न शक्यते। यतोहि तत्त्वमसि इति ब्रह्मात्मभावस्य अनवस्थाविशेषनिबन्धनत्वात् इत्युक्ते अवस्थाविशेषनिबन्धनत्वाभावात्। यदि अवस्थाविशेषे तत् ब्रह्मात्मैक्यम् उच्यते चेत् तत्त्वं भविष्यसि इति वक्तव्यम् आसीत्। तत्त्वं भविष्यसि इति उपदेशो न, तत्त्वम् असि इति उपदेशः। अतः अयम् एकत्वव्यवहारः कालविशेषम् अवस्थाविशेषं वा आदाय श्रुत्या क्रियते इति न। तस्करदृष्टान्तेन च अनृताभिसन्धस्य बन्धनं सत्याभिसन्धस्य च मोक्षं दर्शयन् एकत्वमेव एकं पारमार्थिकं दर्शयति मिथ्याज्ञानविजृम्भितं च नानात्वम् इति। तस्करदृष्टान्तस्तु प्रसिद्धः। तत्र अनेनापि दृष्टान्तेन किं ज्ञायते? अत्र सत्य अनृतविभाग एव अस्ति। श्रुत्या कः विभागः क्रियते? सत्य अनृतविभागः क्रियते। ब्रह्मैव सत्यम्, अन्यद् अनृतम् इति, अन्यद् मिथ्या इति। सत्य अनृतविभागः, सत्यमिथ्याविभागः। ब्रह्मैव सत्यम् अन्यद् मिथ्या इत्ययमेव विभागः श्रुत्या क्रियते इत्यत्र अयं तस्करदृष्टान्तः तात्पर्यग्राहकः। कथम् इत्युक्ते अनृते सत्यत्वबुद्धिः मां रक्षिष्यति इति खलु तस्करेण भ्रान्तं। तस्करस्य तथैव भ्रान्तिरासीत्। अनृतं यदा सत्यत्वेन उपस्थाप्यते, एवं लोके तथा भवन्ति तस्कराः अथवा तत्र ये दुष्टं कार्यं कृतवन्तः ते मया दुष्टं कार्यं कृतम् इति झटिति अङ्गीकुर्वन्ति वा? न अङ्गीकुर्वन्ति। तद् किञ्चित् असत्यं सत्यत्वेन उपस्थाप्यते चेत् मम कार्यं सिद्ध्यति इत्येव व्यवहरन्ति। तद्वदत्र तस्करदृष्टान्तेपि तथैव आसीत्। अनृतं सत्यत्वेन उच्यते चेत् मम रक्षणं भवति इति तस्य चिन्तनम् आसीत्। तथा नास्ति। सः गृहीतः, सः राज्ञा गृहीतः, दण्डाय एव कल्पितः, दण्ड एव तस्मै कल्पितः इति अस्ति। बध्यते न तु मुच्यते। अतः अनेन किं ज्ञायते? सत्याभिसन्धिनः मोक्षः, सत्याभिसन्धस्य मोक्षः इतरस्य बन्धः इत्येव अनेन दृष्टान्तेन प्रदर्श्यते। अनेन च सत्यानृतविभाग एव श्रुत्या क्रियते, न तु उभयं सत्यम् इति। एकत्वं नानात्वं च अवच्छेदकभेदेन स्वीकृत्य एकेन रूपेण एकत्वमपि सत्यम्, अन्येन रूपेण अनेकत्वमपि सत्यम् इति वक्तुं श्रुतेः उद्यमो नास्ति इति ज्ञायते। एकत्वांश एव सत्यः, अनेकत्वांशो मिथ्या इति वक्तुमेव श्रुतेः उद्यमः इति ज्ञायते इत्येव। तस्करदृष्टान्तेन च अनृताभिसन्धस्य बन्धनं सत्याभिसन्धस्य च मोक्षं दर्शयन् एकत्वमेव एकं पारमार्थिकं दर्शयति। एकत्वं दर्शयति इत्युक्ते एकं दर्शयति इत्यर्थः। एकत्वं पारमार्थिकम् इत्युक्ते एकमेव पारमार्थिकम् इति धर्मिप्रधाननिर्देशः। एकत्वमनुपश्यतः इत्यत्र यथा एकत्वमनुपश्यतः इति ईशावास्यश्रुतौ अपि एकम् अनुपश्यतः इत्यर्थः। तत्र को मोहः कः शोकः, एकत्वमनुपश्यतः। मिथ्याज्ञानविजृम्भितं च नानात्वम् उभयसत्यतायां हि कथं व्यवहारगोचरोऽपि जन्तुरनृताभिसन्ध इत्युच्यते। पश्यन्तु, अत्र तस्करदृष्टान्तस्य दार्ष्टान्तिकं किं? तस्करदृष्टान्तस्य दार्ष्टान्तिकम् इदमेव भवति। संसारसत्यत्वाभिमानी बध्यते। संसारे यः सत्यत्वं मन्यते सः बन्धनात् मुक्तो न भवति। तस्मात् मिथ्यात्वबुद्ध्या संसारे सत्यत्वबुद्धिं शिथिलीकृत्य यः सत्यम् एकं
वस्तु अभिसन्धत्ते सः मुच्यते। अयमेव खलु तत्र तस्करदृष्टान्तस्य दार्ष्टान्तिक अंशः। यदि भवदुक्तरीत्या भेदाभेदवादिना उक्तरीत्या उभयं सत्यमित्युच्येत, उभयसत्यतायां हि कथं व्यवहारगोचरोऽपि जन्तुः अनृताभिसन्ध इत्युच्यते। तत्र व्यावहारिकप्रपञ्चस्य सत्यत्वाभिमानं यः करोति सः अनृताभिसन्ध इति कथं वक्तुं शक्यते? सोऽपि सत्याभिसन्ध एव, यतः संसारस्यापि सत्यत्वात्। अतः व्यवहारगोचरः, व्यवहारस्य सत्यतां मन्वानोऽपि सत्यसन्धः इत्येव भविष्यति। अतः तस्करदृष्टान्तस्य आनुगुण्यं न स्यात्। मृत्योस्स मृत्युमाप्नोति यैह नानेव पश्यति इति च भेददृष्टिम् अपवदन् एतदेव दर्शयति। भेददर्शनस्य निन्दा अपि अत्रैव पर्यवस्यति। अतः भेददर्शनस्य निन्दा केवलं दर्शनस्यैव निन्दा इति न, दर्शनविषयस्यापि निन्दायां पर्यवस्यति। यदि दर्शनमेव निन्द्यते कश्चित् तथा वदेत्, मृत्योस्स मृत्युमाप्नोति यैह नानेव पश्यति इत्यस्ति, तर्हि नानात्वं न द्रष्टव्यम् इति। नानात्वं भवति, सत्यमेव तत्, परन्तु नानात्वं न द्रष्टव्यम् इति दर्शनमात्रस्य निन्दा अत्र क्रियते, न तु नानात्वस्य इति कश्चित् वदेत्। तं प्रति वक्तव्यं नाना इव पश्यति इति इव शब्दः मिथ्यात्वसूचकः अस्ति खलु। सत्यं, नाना इव पश्यति इत्यस्ति, नानात्वमिव न द्रष्टव्यम्, एकत्वमेव द्रष्टव्यम् इति प्रकारान्तरेण योजयितुं शक्यते खलु। इव शब्दः मिथ्यात्वं सूचयति इति पश्चात् अस्माभिः वक्तव्यं। ततः पूर्वं विवादकाले किं भवति, कश्चित् अन्यथापि योजयेत्, तथैव योजनीयमिति किमर्थं? तत्र नानात्वदर्शनं, नानात्वचिन्तनं न कर्तव्यं। नानात्वं भवतु नाम, परन्तु त्वया तथा न मन्तव्यम्, एवम् उच्यते खलु। कश्चित् दुष्टो वर्तते, भवतु नाम दुष्टः, भवता तथा न चिन्तनीयं तस्य विषये इति लोके यथा उपदेशः क्रियते कदाचित्, तद्वत् नानात्वं भवतु, नानात्वदृष्टिर्न कर्तव्या इत्येव श्रुतेरुपदेशः इति कश्चित् वदेत्। तं प्रति किं वक्तव्यं? तथा संकोचे किं मानम् इत्येव। यतोहि कश्चित् पदार्थः तथा न द्रष्टव्या, तथैव अस्तु परन्तु तथा न द्रष्टव्यम् इति वक्तुं किञ्चित् कारणम् अपेक्षते। यदि तथैव अस्ति तर्हि तथैव दृश्यताम्। मया कश्चित् दृष्टान्तः उक्तः खलु, कश्चित् लोके दुष्टः वर्तते, सः दुष्टो भवतु, त्वया दुष्टत्वदृष्टिः न कर्तव्या तस्मिन् इति लोके उपदेशः कदाचित् क्रियते, तस्य उपयोगः अस्ति। किमर्थं? दुष्टश्च दुष्टः इत्येव चिन्तयामि, कुतः तथा न कर्तव्यमिति किमर्थम् उच्यते इत्युक्ते किञ्चित् कारणं वक्तुं शक्नुमः। तस्य यः दुष्टोपि सः मार्गे आनेतव्यश्चेत् सौहृदेनैव आनेतुं शक्यते। दुष्टः दुष्टः इति उच्यते चेत् तत् सः मार्गे नागच्छति, तस्मात् तस्य अनुनयनाय दुष्टत्वदृष्टिं विना सौहृददृष्ट्या व्यवहर्तव्यम्। एवञ्च तत्र दुष्टत्वदृष्टिम् अपहाय सौहृददृष्ट्या व्यवहारः कर्तव्यः इत्यस्य किञ्चित् कारणं वर्तते। नो चेत् तत्र दुष्टः दुष्टः इत्येव चिन्तनीयं। किमर्थं तथा सङ्कोचः इत्येव खलु स्यात्। तद्वदेव अत्र यदि जगतः सत्यत्वमेव वास्तविकं तर्हि सत्यत्वदृष्टिः किमर्थं न कर्तव्या इति अदृष्टार्थं वा? आचार्यः दृष्टान्ते मम दुष्टात् कश्चन उपकारः लप्स्यते इति मत्वापि एवं स्यात्, सत्यं, तत्त्वदृष्टिः परित्यज्यते खलु। सम्यक्, तदपि स्यात्। तद्वत् अत्रापि नानात्वदृष्टिपरिहारः नाम परित्यागः मोक्षाय। किमर्थम्? अदृष्टद्वारा वा? यदि अत एव उच्यते अदृष्टार्थमुपदेशो वा। लोके नानात्वमेव सत्यं चेत् नानात्वदृष्टिः किमर्थं परित्यक्तव्या इति चित्तविक्षेपशमनाय इति कथञ्चित् वक्तव्यं। चित्तविक्षेपशमनाय चित्तविक्षेपो मा भूत् इत्येतदर्थं नानात्वदृष्टिः परित्यक्तव्या इत्युच्यते चेत् तथा न। नानात्वदृष्टिपरित्यागेन सर्वं खल्विदं ब्रह्म तज्जलानिति शान्त उपासीत इति। एवं, परन्तु तदपि नानात्वदृष्टिरेव। इदानीं सर्वं खल्विदं ब्रह्म इत्युक्ते ब्रह्मणः सर्वात्मकत्वदृष्टिः सा।
अत एव मया उच्यते इदानीं सर्वात्मकत्वदृष्टिरेव श्रुतिः चित्तस्य विश्रान्त्यर्थम् उपदिशति, न तु एकत्वदृष्टिः। पश्यन्तु, चित्तविक्षेपस्य कारणं नानात्वदृष्टिर्न। नानात्वदृष्टिः इत्यनेन किं विवक्षितमत्र? ब्रह्मणः सर्वात्मकत्वदृष्टिरेव। ब्रह्मणः सर्वात्मकत्वं वास्तविकम् इति दृष्टिरेव। ब्रह्मणः सर्वात्मकत्वं वास्तविकम् इत्युक्ते तज्जलानिति शान्त उपासीत मनश्शान्तिर्भवति इत्येव। सर्वात्मकत्वदृष्ट्या शान्तिर्भवति इत्येव श्रुत्या उक्तम्। एवञ्च ब्रह्मणः सर्वात्मकत्वदृष्टिः परित्यक्तव्या। यदि सर्वात्मकत्वदृष्टौ सत्यां चित्तविक्षेपो भवति तस्माद् एकात्मकत्वदृष्टिर्वक्तव्या स्वीकर्तव्या इति उपदेशः समीचीनो न। अस्माकं चित्तविक्षेपस्य कारणं ब्रह्म सर्वात्मकमिति न चिन्त्यते इति न। विषयेषु आकर्षणं भवति इदमेव। सरलतया उच्यते चेत् तावदेव। विषयेषु आकर्षणवशादेव चित्तविक्षेपो जायते, दुरभिमानवशात् चित्तविक्षेपो जायते इत्येव, अन्यत् किमपि कारणं नास्ति। अतः सर्वात्मकत्वदृष्टिः चित्तविक्षेपकरी भवति, तस्मात् एकात्मकत्वदृष्टिः कर्तव्या इति उपदेशस्य प्रयोजनम् इत्यपि असङ्गतमेव। तस्मात् यदि सर्वात्मकत्वं सत्यं स्यात् तर्हि सर्वात्मकत्वदृष्टिकरणेन मोक्षो न भवति, किन्तु एकात्मकत्वदृष्ट्या एव मोक्षो भवति इति केवलम् अत्यन्तम् अदृष्टकल्पना स्यात्। एवम् अदृष्टमेव, दृष्टद्वारकत्वं नास्ति वा इति, एवं दृष्टद्वारकत्वमेव नास्ति इति भविष्यति। एतत् सर्वम् अयुक्तम्। अस्तु, कथञ्चित् तत्र तथा अर्थवर्णनेपि अर्थवर्णसम्भवेपि इह नावश्यकं, यतोहि मिथ्यात्वश्रुतयः अनेकाः वर्तन्ते इति स्थिते मृत्योस्स मृत्युमाप्नोति य इह नानेव पश्यति इत्येवम्। अत्र तु केवलं दर्शनमात्रस्य निन्दा न, किन्तु नानात्वस्यैव निन्दा। यतः नानात्वं निन्द्यं वर्तते। नानात्वं मिथ्या इति साक्षात् मिथ्यात्वबोधकश्रुतिर्यदा भवति तदा तत् शेषतया तस्यैव निन्दाद्वारा इदं तदर्थवादः इति योजयितुं, तस्य अर्थवादः इति योजयितुं शक्यते। अतः दर्शनमात्रस्य निन्दा न, किन्तु नानात्वस्यापि निन्दा। तस्मात् निन्दाद्वारा नानात्वस्य मिथ्यात्वं लभ्यते। नानात्वस्य मिथ्यात्वम् इति वदामः खलु, तत्रापि नाना भूतस्य मिथ्यात्वं, धर्मिण एव मिथ्यात्वं। धर्मी सत्यः, नानात्वं मिथ्या इत्यपि विवक्षा नास्ति। यथा एकत्वस्य सत्यत्वम् इति वदेव इदम्। एकत्वस्य सत्यत्वं नाम एकं सत्यमित्यर्थः, एकत्वं सत्यमित्यर्थो न। अत्र नानात्वं मिथ्या इत्युक्ते नानात्वमपि मिथ्या, नाना अपि मिथ्या। नानायाः इति न वक्तव्यं, नाना इति अव्ययम्। अतः नानाभूतस्य इदानीं यः इह इत्यस्य ब्रह्मणि इत्यर्थः। ब्रह्मणि नाना इव पश्यति इत्यस्य कः अर्थः? नानात्वं पश्यति इत्यर्थः वा? न, नाना नेह नानास्ति किञ्चन इत्यस्य अर्थः कः? नाना इत्यस्य भेदः अर्थः। नाना इति शब्दस्य विनञ्भ्यां नानान्यौ इति सूत्रेण नाना इति न इति आगच्छति। न इति भेदार्थकनञः सकाशात् पुनः न इति आगच्छति, नाना इत्यव्ययम्। भेदः, भेदं पश्यति इत्यर्थः। भेदमात्रस्य निन्दा क्रियते। नेह नानास्ति किञ्चन इत्यत्र कथम् अर्थं वर्णयामः? इह ब्रह्मणि किञ्चन नाना नास्ति। किञ्चन नाना इत्युक्ते नाना शब्दस्य भेदः इत्यर्थः। किञ्चन शब्दः भेदवन्तं धर्मिणं वदति। एवञ्च भेदेन नाना शब्दस्य अनेकः इति नार्थो वा? न, नाना शब्दस्य भेदः इत्यर्थः। एतदर्थमेव मया सूत्रम् उक्तम्। अनेकः इति आर्थिकः अर्थः। एवं नानाजनाः आगताः इत्युक्ते बहवः आगताः इति लभ्यते खलु। एवम् अनेके जनाः तत् भवति, तस्मिन् अर्थे प्रयोगः अस्ति, परन्तु साक्षात् शब्दात् लभ्यमानः अर्थो न। नेह नानास्ति किञ्चन इत्यत्रापि नाना शब्देन भेदः उच्यते। नाना किञ्चन इत्युक्ते भेदवत् किञ्चित् इत्यर्थः। भेदवत् किञ्चित् यत् प्रतीयते
भेदविशिष्टं यत्किञ्चित् प्रतीयते तत्सर्वं नास्ति इति श्रुतेरर्थः। कुत्र नास्ति? इह नास्ति। इह इत्यनेन पूर्वप्रकृतं ब्रह्म अनुद्यते। इह नाना किञ्चिन् नास्ति। नाना नाना शब्दस्य भेदः अर्थः नाना भेदवत् नानात्ववत् अत एव नानात्वम् अस्तु अत्रापि तथैव नानात्वम् इत्यस्य नाना इत्यस्य भेदः नानात्वम् इत्यस्यापि भेद इत्येव अर्थः नानात्वम् इत्यस्यापि भेद इत्येव अर्थः अत एव नानात्वम् इत्युक्ते भेदत्वम् इति अर्थे व्यवहारो नास्ति नानात्वम् इति धर्मिप्रधाननिर्देशः नानात्वम् इति वस्तुगत्या अस्माभिः भेदः इत्यर्थे नानात्वम् इति शब्दः प्रयुज्यते सः धर्मिप्रधाननिर्देशः नानाशब्दस्यैव भेदः वाच्यार्थः परन्तु लोकव्यवहारे तु अन्यादृशं भवति नानात्वम् इति भेदः इत्यस्यां भेदविवक्षायां नानात्वम् इति शब्दप्रयोगः क्रियते नानात्वम् इत्यस्य भेदः इत्यर्थे सः धर्मिप्रधाननिर्देशः इति अवगन्तव्यम् एवं स्थितिः तत्र शब्दस्य अस्तु अत्रापि यः नानेव पश्यति तत्रापि यः ब्रह्मणि यः भेदं पश्यति इत्यर्थः न भेदविशिष्टं पश्यति भेदवत् यत्किञ्चित् पश्यति भेद नाम स्वाश्रये लक्षण नाना शब्दस्य एवं वक्तव्यम् अत्र तु नेह नानास्ति किञ्चन इति धर्मिपरं पदं वर्तते अत्र नास्ति इति कृत्वा अत्रापि योजनीयं तद्वदेव ब्रह्मणि नानात्वं पश्यति इति यथाश्रुतार्थस्वीकारे किं भवति ब्रह्मणः अनेकत्वं पश्यति इति स्यात् तदपि योजयितुं शक्यते न शक्यते इति न यतः ब्रह्मणि अनेकत्वं पश्यति इति कथम् अनेकत्वम् इदानीम् अत्रत्य पूर्वपक्षिणा उक्तरीत्या अनेकात्मकत्वाद् अनेकत्वं ब्रह्मणः तदपि भवति किल ब्रह्मणः अनेकात्मकत्वाद् अनेकत्वं पश्यति ब्रह्मण्येव अनेकत्वं पश्यति अनेकत्वं तदेव अनेकत्वं पश्यति इति नाना पश्यति इत्यनेन आगतं वा लभ्यते भवति तदपि भवति अनेकं पश्यति अनेकत्वं पश्यति अर्थभेदः अस्ति किल द्वयमपि सङ्ग्रहीतुं शक्यते अनेकत्वदर्शनमपि निन्द्यते अनेकदर्शनमपि निन्द्यते तावदेव मृत्योस्समर्तिमाप्नोति यैह नानेव पश्यति इति च भेददृष्टिम् अपवदन् भेददृष्टिः पश्यतु नानाशब्दस्य भेदः एव अर्थः अतः भेददृष्टिम् अपवदन् साक्षात् श्रुतिः भेददृष्टिमेव अपवदति इति अङ्गीकरोति भाष्यकारः परन्तु भेददृष्टेरपवादः कदा युज्यते भेदवतः मिथ्यात्वे सत्येव युज्यते न अन्यथा इति भेदवतः भेदेन प्रतीयमानस्य सर्वस्यापि मिथ्यात्वम् अनया श्रुत्यापि लभ्यते न च अस्मिन् दर्शने ज्ञानान् मोक्ष इत्युपपद्यते अस्मिन् दर्शने इत्युक्ते परमते इत्यर्थः अस्माकं मतेन भेदोपि सत्यः अभेदोपि सत्यः इति मते ब्रह्मणः अनेकात्मकत्वमपि सत्यम् इति मते ज्ञानात् मोक्षः इति न उपपद्यते कुतः ज्ञानं मोक्षाय कदा उपयुज्येत अज्ञाननिवर्तकत्वेन अज्ञाननिवर्तकस्य ज्ञानस्य मोक्षं प्रति उपयोगः कदा स्यात् संसारः सर्वोपि अज्ञानकार्यं स्यात् यदि अज्ञानकार्यं न भवति संसारः तर्हि ज्ञानं मोक्षाय उपदिश्यमानं व्यर्थं स्यात् अज्ञानकार्यत्वं संसारस्य कदा वक्तुं शक्येत मिथ्यात्वे सत्येव न तु सत्यत्वे अतः जगत्सत्यत्ववादे ब्रह्मणः अनेकात्मकत्वमपि सत्यं ब्रह्मणः अनेकात्मकत्वं सत्यम् इत्युच्यते चेत् अनेकमपि सत्यम् इति आयाति किल अतः जगत्सत्यत्ववाद एव अयम् इति भविष्यति ब्रह्मणः अनेकात्मकत्वं सत्यम् इति कदा वक्तव्यम् अनेकं सत्यं चेदेव अतः ब्रह्मणः अनेकात्मकत्वं सत्यम् इति वदन् अयं पूर्वपक्षी प्रपञ्चोपि सत्यः इति अङ्गीकरोति इति आयातं तर्हि तस्य अज्ञानकार्यत्वं न वक्तव्यं यदि अज्ञानकार्यत्वं न भवति तर्हि अज्ञाननिवृत्त्या निवृत्तिर्न भवति तर्हि अज्ञाननिवर्तकस्य ज्ञानस्य मोक्षं प्रति उपयोगो न स्यात् इति आशयः
न च अस्मिन् दर्शने ज्ञानान् मोक्षः इत्युपपद्यते नैव उपपद्यते सम्यक् अनपोद्यस्य कस्यचित् मिथ्याज्ञानस्य संसारकारणत्वेन अनभ्युपगमात् मिथ्याज्ञानं नाम मिथ्याभूतम् अज्ञानम् इत्यर्थः सम्यक् ज्ञान अनपोद्यस्य कस्यचित् मिथ्याभूतस्य अज्ञानस्य संसारकारणत्वेन भवता अस्वीकृतत्वात् उभयसत्यतायां हि कथम् एकत्वज्ञानेन नानात्वज्ञानम् अपनुद्यते इत्युच्यते एकत्वज्ञानेन नानात्वज्ञानम् अपनुद्यते इति उभयसत्यतापक्षे नैव उपपादयितुं शक्यते। एतावत्पर्यन्तं तस्य खण्डनं कृतम्। इतः परं सः अस्मान् पृच्छति मिथ्यात्ववादिनाम् उपरि तेन कानिचित् दूषणानि आपाद्यन्ते ननु एकत्व एकान्ताभ्युपगमे नानात्वाभावात् प्रत्यक्षादीनि लौकिकानि प्रमाणानि व्याहन्येरन् निर्विषयत्वात् स्थाण्वादिष्विव पुरुषादिज्ञानानि। अयं प्रसिद्धः प्रश्नः। यदि एकत्वमेव एकान्तं नाम एकत्वमेव सत्यम् इति एकत्वैकान्ताभ्युपगमे इत्यस्य अर्थः कः? एकत्वमेव सत्यं न तु अनेकत्वम् इति यदि उच्यते अत्र सर्वत्र एकत्वम् इति धर्मीप्रधाननिर्देशः इति मया पुनः पुनः नोच्यते, युष्माभिः अवगन्तव्यम्। एकत्वमेव सत्यम् इत्युक्ते एकमेव सत्यम् इत्यर्थः। सर्वोऽप्ययं धर्मीप्रधाननिर्देशः। जागरूकतया भवितव्यम्, अन्यथा कश्चित् धर्मः सत्यत्वेन उच्यते इति स्यात्, तथा न। ननु एकत्वैकान्ताभ्युपगमे नानात्वस्य मिथ्यात्वात् प्रत्यक्षादीनि लौकिकानि प्रमाणानि व्याहन्येरन् तेषां प्रामाण्यं न स्यात्। एवञ्च निर्विषयत्वं स्यात्। स्थाण्वादिष्व पुरुषादिज्ञानानि निर्विषयत्वं स्यादित्यस्य कोऽर्थः? वास्तविकवस्तुविषयकत्वं न स्यात्। स्थाण्वादिष्व पुरुषादिज्ञानानि यथा अप्रमाणानि भवन्ति तथैव स्युः। प्रत्यक्षादिज्ञानं प्रत्यक्षादिप्रमाणं प्रमां जनयति इति वक्तुं न शक्येत। प्रत्यक्षादिप्रमाणानां प्रमाजनकत्वं न स्यात्, तथा च प्रमाणत्वव्यवहारोऽपि न स्यात्। तथा विधिप्रतिषेधशास्त्रमपि भेदापेक्षत्वात् तद्भावे व्याहन्येत। विधिशास्त्रं प्रतिषेधशास्त्रं कर्मकाण्डवाक्यानि सर्वाण्यपि अप्रमाणानि स्युः। न केवलं तत्, मोक्षशास्त्रस्यापि शिष्यशासित्रादिभेदापेक्षत्वात् तद्भावे व्याघातः स्यात्। मोक्षशास्त्रस्यापि शास्त्रं यत्किमपि शास्त्रं भेदम् अनुद्यैव प्रवर्तते। अध्यासभाष्ये इदम् उक्तमेव। मोक्षशास्त्रस्यापि शिष्यः अपेक्षते, शासितः अपेक्षते इत्येवं भेदापेक्षत्वात् तद्भावे व्याघातः स्यात्। कथञ्च अनृतेन मोक्षशास्त्रेण प्रतिपादितस्य आत्मैकत्वस्य सत्यत्वम् उपपद्येत इति। मोक्षशास्त्रस्यापि एवम् अप्रामाण्यं वक्तव्यं स्यात् इति कृत्वा अप्रमाणेन मोक्षशास्त्रेण प्रतिपादितस्य आत्मैकत्वस्य सत्यत्वं कथम् उपपद्येत इति अन्ततो गत्वा यः सिद्धान्तः भवता कर्तुमिष्टः सोऽपि व्याहन्येत। एवञ्च कर्मकाण्डवाक्यानाम् अप्रामाण्यं भवति चेत् भवतु नाम मोक्षशास्त्रस्यैव प्रामाण्यं मया व्यवस्थापनीयम् इति न वक्तव्यं। मोक्षशास्त्रस्यापि अनया रीत्या अप्रामाण्यमेव भविष्यति इति अयं प्रसिद्धः प्रश्नः। समाधानञ्च प्रसिद्धम्। अत्रोच्यते नैष दोषः सर्वव्यवहाराणामेव प्राग्ब्रह्मात्मता विज्ञानात् सत्यत्वोपपत्तेः। एवं खलु ब्रह्मज्ञानपर्यन्तं ब्रह्मज्ञाने खलु घटादयः यत्रत्वस्य सर्वमात्मैवाभूत् इति तत्र असत्याः इति तत् व्यवहारनिवृत्तिरेव ततः परं तावत्पर्यन्तं तु सत्यत्वमेव इति। अस्य कोऽर्थः? तावत्पर्यन्तं सत्यत्वं पश्चात् मिथ्यात्वम् इति वा? एवं व्यवहरन्ति खलु जनाः। मोक्षशास्त्रे ये उपन्यासं कुर्वन्ति मोक्षपर्यन्तं संसारः सत्यः, अनन्तरं मिथ्या भवति इति वा? इत्युक्ते व्यावहारिकं सत्यत्वमिति। मोक्षपर्यन्तव्यवहारयोग्यं यत् सत्यत्वम् इत्यस्य व्यावहारिकसत्यत्वम् इति अभिप्रायेण तथा वक्तव्यं।
मोक्षपर्यन्तं पारमार्थिकसत्यत्वम् अनन्तरं व्यावहारिकसत्यत्वम् इति नास्ति। व्यावहारिकसत्यं चेत् सर्वदा व्यावहारिकसत्यम् इत्येव। अतः अबाधितत्वम् अनधिगत अबाधितार्थविषयकज्ञानत्वं प्रमात्वम् इत्यत्र अबाधितत्वं तादृशमेव निवेशितमस्ति। तादृशप्रमाजनकत्वं प्रमाणत्वम् इत्येवं प्रमाणलक्षणेपि ब्रह्मज्ञानपर्यन्त अबाधित अर्थविषयकज्ञानजनकत्वमेव प्रमाणत्वं वक्तव्यम्। एतादृशं प्रमाणत्वं प्रत्यक्षस्यापि अस्ति, प्रत्यक्षप्रमाणस्यापि अस्ति। अतः प्रामाण्यहानिर्नास्ति इति अस्माभिः परिष्कृतभाषया वक्तव्यम्। नैष दोषः सर्वव्यवहाराणामेव प्राग्ब्रह्मात्मता विज्ञानात् सत्यत्वोपपत्तेः स्वप्नव्यवहारस्य इव प्राक्प्रबोधात् इति। सत्यत्वोपपत्तेः इत्युक्ते सत्यत्वेन व्यवहारः तत् कार्यकारित्वं च उपपद्यते। स्वप्नव्यवहारस्य इव प्राक्प्रबोधात् यावद्धि न सत्यात्मैकत्वप्रतिपत्तिः तावत् प्रमाणप्रमेयफललक्षणेषु विकारेषु अनृतत्वबुद्धिर्न कस्यचित् उत्पद्यते। नोत्पद्यते वा? यावत्पर्यन्तं ब्रह्मसाक्षात्कारो न जायते तावत्पर्यन्तं प्रमाणप्रमेयफललक्षणेषु विकारेषु अनृतत्वबुद्धिरेव कस्यापि नोत्पद्यते इत्युक्ते इदानीं शास्त्रं पठित्वा अस्माभिः किं ज्ञातम् इति स्यात्। अतः अनृतत्वबुद्धिरुत्पद्यते, परन्तु सा बुद्धिः परोक्षा इति कृत्वा बाधिका न भवति। अपरोक्षब्रह्मं प्रति अपरोक्षज्ञानमेव निवर्तकम्। अपरोक्षभ्रमस्य उच्छेदिका न भवति इति कृत्वा लोकव्यवहारस्य कोऽपि क्लेशो नास्ति। लोकव्यवहारोपि अनुवर्तते। शास्त्रेण या जायमाना मिथ्यात्वबुद्धिः सापि अनुवर्तते। उभयं समानाधिकरणेन परिपालयितुं शक्यते। परन्तु शनैः किं भवति, मनननिधिध्यासनादिभिः यदा शास्त्रजन्या बुद्धिः दृढी भवति तदानीं जगति सत्यत्वबुद्धिः शिथिली भवति। तदा क्रमेण चित्तशुद्धौ सत्यां ब्रह्मात्मैकत्वविज्ञानम् उपपद्यते इति। अन्यथा प्रयोजनमेव नास्ति। शास्त्रजन्यायाः मिथ्यात्वबुद्धेः उपयोगः एव न स्यात्। इदानीं यथा सा अदृढा सर्वकालेपि एवमेव भवति इत्युक्ते तस्य प्रयोजनं न भवति। अतः मनननिधिध्यासनादिना इयं मिथ्यात्वबुद्धिः दृढी भवति इति वक्तुं शक्यते। इयं यावती दृढा जायते तावता सत्यत्वबुद्धिः शिथिली भवति। एवं क्रमेण मोक्षमार्गः चिन्तितः अस्ति। यावद्धि न सत्यात्मैकत्वप्रतिपत्तिः तावत् प्रमाणप्रमेयफललक्षणेषु विकारेषु अनृतत्वबुद्धिर्न कस्यचित् उत्पद्यते। अपरोक्षायाः संसारसत्यत्वबुद्धिर्बाधिका उच्छेदिका बुद्धिर्न एतावता उत्पद्यते। विकारानेव तु अहं ममेत्याविद्यया आत्मीयेन भावेन सर्वो जन्तुः प्रतिपद्यते स्वाभाविकीं ब्रह्मात्मतां हित्वा विकारानेव शरीरेन्द्रियादीन् अहं मम इत्यादि आत्मीयेन भावेन सर्वो जन्तुः प्रतिपद्यते। तस्मात् प्राक् ब्रह्मात्मता प्रतिबोधात् उपपन्नः सर्वो लौकिको वैदिकश्च व्यवहारः। यथा सुप्तस्य प्राकृतस्य जनस्य स्वप्ने उच्चावचान् भावान् पश्यतः निश्चितमेव प्रत्यक्षाभिमतं विज्ञानं भवति प्राक् प्रबोधात्। निश्चितमेव विज्ञानं भवति, न तु सन्देहात्मकं। स्वप्ने इदं सर्वं यद् दृश्यते तत् सम्यक् वा न वा इति शङ्का एव न जायते स्वप्ने। किन्तु निश्चितमेव प्रत्यक्षाभिमतं विज्ञानं, प्रत्यक्षविज्ञानमिति न वक्तुं शक्यते, परन्तु प्रत्यक्षसदृशं विज्ञानम् इन्द्रियजन्यमिति न भवति खलु। अतः प्रत्यक्षाभिमतमित्युक्तं, प्रत्यक्षविज्ञानमिति नोक्तं। प्रत्यक्षत्वेन अभिमन्यमानं किञ्चित् विज्ञानं स्वप्ने जायते। तच्च विज्ञानं यदा जायते तत् निश्चयात्मकमेव ज्ञायते, न तु जायते, न तु संशयात्मकम् इति। यथा स्वप्नव्यवहारः प्राक् प्रबोधात् निर्बाधं सम्यक् प्रवर्तते, तद्दृष्टान्तेन अयं सर्वोपि जाग्रद्व्यवहारः प्रवर्तमानः अस्ति। अस्माकं मते स्वाप्निकपदार्थानां विज्ञानमपि प्रत्यक्षात्मकं विज्ञानमेव खलु साक्षिवेद्यत्वात्। तदस्तु, परन्तु इन्द्रियजन्यत्वं नास्ति, तदभिप्रायेण उक्तम्। एवं
जाग्रत्काले यथा प्रत्यक्षविज्ञानम् इन्द्रियजन्यं जायते तन्नास्ति इत्यभिप्रायेण तथा लोकरीत्या उक्तं साक्षी विज्ञानमिति रीत्या तत् प्रत्यक्षमेव अत एव प्रत्यक्षत्वव्यवहारः साक्षी भाष्यत्वात् वक्तव्यः केवलसाक्षिवेद्यत्वात् इदं तु सामान्यलोकमर्यादया लिखितं इन्द्रियजन्यं नास्ति इति कृत्वा प्रत्यक्षत्वेन अभिमतम् इत्युक्तं तावदेव प्राक्प्रबोधः न च प्रत्यक्षाभासाभिप्रायस्तत्काले भवति तद्वत् अयं सर्वोपि प्रत्यक्षाभासः इति स्वप्नं पश्यन् पुरुषः नावगच्छति इति वदेव अस्मदीयः जाग्रद्व्यवहारोऽपि योजनीयः तद्वत् इति एवञ्च किं जातं प्रश्नस्य उत्तरम् उक्त्वा किं समर्थितमिदानीं न केवलं सर्वेषां प्रमाणानां प्रत्यक्षस्य आगमस्य मोक्षशास्त्रपर्यन्तस्य सर्वस्यापि प्रमाणस्य उपयोगः संसारदशायामेव अस्ति प्राक्प्रबोधात् ब्रह्मसाक्षात्कारात् पूर्वमेव अस्ति इति कृत्वा तेषां व्यावहारिकमेव सत्यत्वं न तु पारमार्थिकम् इत्येव आगतं तर्हि मोक्षशास्त्रस्यापि तथैव इत्यागतं वेदान्तवाक्यानामपि मिथ्यात्वम् आगतं तदानीं तदादाय प्रश्नः कथं तु असत्येन वेदान्तवाक्येन सत्यस्य ब्रह्मात्मत्वस्य उपपद्येत न हि रज्जुसर्पेण दष्टो म्रियते नापि मृगतृष्णिका अंभसा पानावगाहनादि प्रयोजनं क्रियते इति अयं प्रश्नः कीदृशः प्रसिद्धः प्रश्नः कथं तु असत्येन वेदान्तवाक्येन सत्यस्य ब्रह्मात्मत्वस्य प्रतिपत्तिरुपपद्येत इति कुतः न उपपद्येत अयं प्रश्न एव कुतः इति प्रष्टव्यम् आदौ वेदान्तवाक्यं मिथ्या भवतु मिथ्याभूतेन वेदान्तवाक्येन सत्यं कथं ज्ञायते वस्तुगत्या अयं प्रश्नः अस्य उत्तरम् उक्तं चेदपि जनानां झटिति तत्र तृप्तिर्न भवति इत्यस्य कारणं सम्यक् अवगन्तव्यम् अस्माभिः यादृशं मिथ्यात्वं वेदान्तवाक्यानाम् उक्तं जनानां बुद्धौ तथा न भवति यतोहि किञ्चित् वाक्यं मिथ्या इति यदा उच्यते तदा श्रोतॄणाम् अन्य एव अभिप्रायः लभ्यते वाक्यं प्रदर्श्य इदं वाक्यं मिथ्या इत्युक्ते वाक्ये मिथ्यात्वव्यवहारः कदा भवति असत्यम् इति अभिप्रायेण भवति अयम् असत्यं वदति भोः मिथ्या नोच्यताम् इत्युच्यते खलु मिथ्या नोच्यताम् इत्यस्य कोऽर्थः असत्यं न उच्यताम् इत्यर्थः एवञ्च उच्यमानो विषयः बाधितः यदा भवति तदा वाक्यं मिथ्या इति लोके व्यवहारः एवञ्च वेदान्तवाक्यं मिथ्या इत्युक्ते वेदान्तवाक्यं अनृतम् इति अभिप्रायः प्रतीयेत तदानीं क्लेश एव यदि वेदान्तवाक्यं तत्र देवदत्तः अनृतं वदति इतिवत् मिथ्या वदति इत्यभिप्रायेण वेदान्तवाक्यं मिथ्या इति यदि अस्माभिरुक्तं स्यात् तर्हि वेदान्तवाक्येन सत्यं वस्तु उपस्थापयितुं न शक्यते एवञ्च वेदान्तवाक्ये विद्यमानं मिथ्यात्वम् असत्यार्थप्रतिपादकत्वरूपं मिथ्यात्वं यदि स्यात् तर्हि अयं प्रश्नः सङ्गत एव असत्येन वेदान्तवाक्येन सत्यस्य ब्रह्मात्मत्वस्य प्रतीतिः कथम् इति परन्तु अस्माभिः वेदान्तवाक्यं मिथ्या इति केनाभिप्रायेण उच्यते वेदान्तवाक्यं किमपि अनृतं वदति इति न अनृतार्थप्रतिपादकत्वरूपं मिथ्यात्वम् अत्र न तद् लोके अन्याभिप्रायेण उच्यते अत एव वाक्ये मिथ्यात्वं विशिष्य लोके यद् व्यवह्रियते तदत्र नाभिप्रेतं किन्तु वेदान्तवाक्यं मिथ्या इत्युक्ते यथा घटो मिथ्या पटो मिथ्या वेदादिप्रपञ्चो मिथ्या तद्वत् प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगी इत्यर्थ अभिप्रायेण उच्यते प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वं ज्ञाननिवर्त्यत्वम् इत्यादि यद् मिथ्यात्वलक्षणं तद् घटपटादिप्रपञ्चे यथा अस्ति वेदान्तवाक्येऽपि अस्ति तावदेव तादृशं मिथ्यात्वं वेदान्तवाक्ये अस्ति इत्येतावता तस्य सत्यार्थप्रतिपादकत्वं न भवति इति आयाति वा
अवश्यं न आयाति। वाक्यस्य प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वमस्ति इत्येतावता तद्वाक्यं सत्यं वस्तु उपस्थापयितुं न प्रभवति इति नास्ति। तावदेव। कथम् इत्युक्ते स्वप्ने कश्चित् आचार्यः आगतः, तेन ब्रह्मसत्यम् इति उपदेशः कृतः इति मन्यताम्। स्वप्ने कश्चित् आचार्यः माम् उपदेष्टुम् आगतवान्, तेन आचार्येण किम् उक्तं? ब्रह्मसत्यम् इत्युक्तम्। इदानीं स्वप्ने यः आगतः आचार्यः सः मिथ्या, तस्य वाक्यमपि मिथ्या, परन्तु वाक्येन उक्तस्तु विषयः समीचीनः। अतः प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वरूपं मिथ्यात्वं वेदान्तवाक्ये वर्तते इति एतावन्मात्रेण तेन सत्यं वस्तु बोधयितुं न शक्यते इति क्लेशो नास्ति इत्येव समाधानं वक्तव्यम्। एतद् आपाततः प्रश्नः क्रियते तावदेव। कथं तु असत्येन वेदान्तवाक्येन सत्यस्य ब्रह्मात्मत्वस्य प्रतिपत्तिरुपपद्येत, न हि रज्जुसर्पेण दष्टो म्रियते। रज्जुसर्पेण दष्टः न हि मरणं प्राप्नोति, सर्पेण दष्टस्तु म्रियते। रज्जुसर्पस्तु सर्पाभासः, तेन दष्टस्तु न म्रियते। नापि मृगतृष्णिकाम्भसा पान अवगाहनादिप्रयोजनं क्रियते इति नैष दोषः। भाष्यकारैः किं क्रियते? एवं नास्ति भोः, तत्रापि सत्य भवदुक्तदृष्टान्तः तथैव एकान्तेन स्वीकर्तुं न शक्यते इत्यभिप्रायेण खण्डनं करोति। नैष दोषः शङ्काविषादिनिमित्त मरणादिकार्योपलब्धेः इति। तत्र असत्येन सत्यं कार्यं क्रियते इति, सत्यं कार्यं न सम्पाद्यते इति नास्ति इति प्रतिपाद्यते। तत्र सत्यं कार्यं नाम किमपि कार्यं सत्यमस्ति वा एवं न प्रष्टव्यम्। इदानीं लोके प्रातिभासिकं व्यावहारिकं च आदाय दृष्टान्तः खलु प्रदर्शनीयः, तदर्थम् उच्यते। प्रातिभासिकेन पदार्थेन व्यावहारिकं किञ्चित् कार्यं सम्पाद्यते इति यदि समर्थयितुं शक्यते तर्हि अस्माकं व्यावहारिकेण पदार्थेन पारमार्थिकं किञ्चित् सम्पादयितुं शक्यते इति समर्थयितुं शक्यते। अत्र पारमार्थिकं किञ्चित् जननीयं किमपि नास्ति, पारमार्थिकं कार्यम् इति किमपि नास्ति। तथापि व्यावहारिकं कार्यम् इत्यस्ति किल, अतः केवलं दृष्टान्तविधया इदम् उच्यते तावदेव मन्तव्यं। प्रातिभासिकेन पदार्थेन व्यावहारिकं कार्यं सिद्ध्यति इत्येतदर्थं दृष्टान्तः प्रदर्श्यते। तत् तथैव दार्ष्टान्तिके न योजनीयं। यदि योज्येत किं भवति? व्यावहारिकेण केनचित् पदार्थेन पारमार्थिकं कार्यं सिद्ध्यति इति न, एवं न वक्तव्यं। यथा पारमार्थिकं कार्यमित्येव नास्ति, पारमार्थिकं कार्यमिति किञ्चित् अस्ति वा? तथा नास्ति। परन्तु दार्ष्टान्तिकं किमस्ति? व्यावहारिकेण केनचित् पदार्थेन पारमार्थिकं वस्तु ज्ञाप्यते इत्येव। ज्ञाप्यमानस्य वस्तुनैव पारमार्थिकत्वं, तद्विषयकज्ञानमपि पारमार्थिकमिति नावश्यकम्। सत्यं ज्ञानम् अनन्तं ब्रह्म इति व्यावहारिकेण वाक्येन वस्तुतः सत्यस्य ब्रह्मणः उपदेशः क्रियते। सः उपदेशो वा उपदेशकरणं वा उपदेशेन जायमानं ज्ञानं वा सत्यम् इति न वक्तव्यं। वृत्तिरूपं तत् मिथ्या एव, तस्य विषयस्तु सत्यो भवति, तावदेव अपेक्षते। तदर्थं कश्चित् दृष्टान्तः कथञ्चित् आवश्यकः, तावदेव। वस्तुतः दृष्टान्तोपि न आवश्यकं, यथा प्रश्न एव नास्ति। अत्र वस्तुतो विचार्यमाणे प्रश्न एव नास्ति, मया उक्त एव दृष्टान्तः वक्तव्यः। यदि अपेक्षते सः दृष्टान्तः समीचीनतरः, सम्यक् बोद्धुं शक्यते। स्वाप्निकवाक्येनापि सत्यं वस्तु उपदिश्यते, तद् वक्तुं शक्यते। अत्र तु भाष्यकारैः दीयमानस्तु दृष्टान्तः केनाभिप्रायेण इति चेत् एवमेव। प्रातिभासिकस्य पदार्थस्य अर्थक्रियाकारित्वं नास्ति, व्यावहारिक अर्थक्रियाकारित्वं नास्ति इति न मन्तव्यं, तावदेव। मिथ्याभूतस्यापि अर्थक्रियाकारित्वं भवति। वेदान्तवाक्यस्य मिथ्यात्वे ततः ब्रह्मात्मैकत्वप्रतिपत्तिर्भवति वा? भवति, अवश्यं भवति। अर्थक्रियाकारित्वं मिथ्याभूतस्यापि अस्ति इति प्रदर्शनीयं। तदर्थम् अत्र प्रकृतदृष्टान्तेन किं क्रियते? प्रातिभासिकस्य पदार्थस्य स्वापेक्षया अधिकसत्ताक अर्थक्रियाकारित्वं,
अधिकसत्ताकं किञ्चित् कार्यं जायते तत्र उदाहरणं शङ्काविषादिनिमित्तमरणादिकार्योपलब्धेः इति शङ्काविषयेणापि म्रियते शङ्काविषम् इति लोके व्यवहारः शङ्काविषम् इत्यस्य कोऽर्थः किञ्चित् द्रवं पीतं तद् विषम् इति भ्रमः कस्यचित् जातः तदेव शङ्काविषम् इत्युच्यते वस्तुगत्या शङ्काशब्दस्य तत्र शङ्का इत्यर्थो न मया पीतं द्रव्यं विषं वा न वा इति शङ्का अत्र विवक्षिता न शङ्कामात्रेण मरणं न भवति शङ्का चेत् तत्र परिहाराय यत्नः एव क्रियेत परन्तु कस्यचित् भ्रमात्मकनिश्चयो जातः मया विषमेव पीतम् इति तदा एव मरणपर्यन्तम् आपादयितुं शक्यते तत्र मरणं भवति मरणपर्यन्तं कार्यं लोके दृश्यते मरणं भवति वा इत्युक्ते तावत् दूरं न भवति चेदपि कदाचित् मरणमपि लोके अस्ति तथा लोके प्रसिद्धमस्ति तत्कृत भयं वा विकारविक्षेपो वा सर्वं लोके द्रष्टुं शक्यते सर्वं व्यावहारिकमेव भवति तत् आलेपि उक्तमस्ति नाम भ्रमात् मरणं भवितुमर्हति अवश्यं भवति तत् लोके बहूनाम् अनुभवः एव अस्ति तत्र किञ्चित् पीतम् इदं यत् पानयोग्यं द्रव्यं तन्न इति केनचित् उच्यते झटिति वमनं क्रियते मनुष्यैः पानयोग्यमिति मत्वा पीतं तत् पानयोग्यं न इति केनचित् उक्ते झटिति वमनं जायते तत्सर्वं व्यावहारिकम् इति शङ्काविषादिनिमित्तमरणादिकार्योपलब्धेः स्वप्नदर्शनावस्थस्य च सर्पदंशन उदकस्नानादिकार्यदर्शनात् तत्र एतादृशदृष्टान्ताः दत्ताः तत् कार्यमप्यनृतमेव इति चेत् ब्रूयात् अत्र ब्रूमः यद्यपि स्वप्नदर्शनावस्थस्य पश्यन्तु अत्र स्वप्नदृष्टान्तोपि दत्तः पूर्वस्मिन् दृष्टान्ते किं भवति किञ्चित् वैषम्यं भवति द्वितीयदृष्टान्तदानं सार्थकं यतोहि शङ्काविषस्थले मरणपर्यन्तं दृश्यते इत्युक्तं खलु तत् किं भ्रमविषयीभूतस्य विषस्य कार्यं वा तत्र प्रातिभासिकपदार्थः कः भ्रमविषयीभूतं विषं न तु भ्रमः भ्रमस्तु भ्रमात्मकं ज्ञानम् उत्पन्नमेव खलु तस्य तद् व्यावहारिकमेव कार्यं प्रातिभासिकपदार्थेन व्यावहारिक अर्थक्रिया जायते प्रातिभासिकेन पदार्थेन व्यावहारिकं किञ्चित् जायते इति भवता प्रदर्शनीयं तदर्थं दृष्टान्तो दत्तश्चेत् इदं न सङ्गच्छते इति कश्चित् पृच्छेत् कथम् इत्युक्ते वस्तुगत्या क्षीरं वर्तते क्षीरे विषत्वबुद्धिः कस्यचित् विषत्वभ्रमो जातः कस्यचित् इति मन्यतां तादृशं स्थलम् उदाहरामः वस्तुगत्या तत् क्षीरं परन्तु इदं विषमेव इति एकस्य भ्रमो जातः इदानीं भ्रमविषयीभूतं तत्र विषं किञ्चित् प्रातिभासिकम् अस्ति तेन भ्रमविषयीभूतेन विषयेण तस्य मरणं जायते इति वक्तव्यं परन्तु एवं वक्तुं न शक्यते भ्रमविषयीभूतेन विषयेण कथं मरणं भवति विषज्ञानेन खलु विषभ्रमेण मरणं भवति वा भ्रमोऽपि प्रातिभासिकः खलु एवं सत्यं तत्र महती चर्चा अस्ति सिद्ध्यादौ अयं विषयः महत्याः चर्चायाः स्थानम् अत्र एवं तत्र कथं योजनीयमिति भ्रमः प्रातिभासिकः शुक्तिरूप्यमपि प्रातिभासिकं तद्वदेव खलु तत्र तर्हि लोके मम भ्रमोऽपि न जातः इति उच्यते वा शुक्तिरूप्यं नास्ति इति उच्यते यद् निषिध्यते तस्य खलु भ्रमत्वं वक्तव्यम् अस्तु अतः किञ्चित् तद् चिन्त्यताम् एवं भवदुक्तं सम्यक् न इति न अहं योजयामि द्वयमपि वक्तुं शक्यते भवता कथम् उक्तं भ्रमोऽपि प्रातिभासिकः खलु इति भ्रमोऽपि प्रातिभासिकः इति कथं वक्तव्यम् इत्युक्ते तत्र अविद्यावृत्त्यभिप्रायेण शुक्तिरूप्यं यथा प्रातिभासिकं तादृशशुक्तिरूप्याकारा या अविद्यावृत्तिः सापि प्रातिभासिकी तद्वदत्र शङ्काविषं प्रातिभासिकं चेत्
विषयविषयिणी या अविद्यावृत्तिः भ्रमात्मिका वृत्तिः सा वृत्तिरपि प्रातिभासिकी इति स्वीकृत्य वक्तव्यम्। तत् सम्यगेव। अतः अज्ञानं रजताकारेण रजतज्ञानाकारेण च परिणमते अस्ति किल। अतः तत्र रजतज्ञानम् इत्यस्य कोऽर्थः अविद्यावृत्तिः इत्यर्थः, सापि प्रातिभासिकी। अतः सम्यगेव तद् योजयितुं शक्यते। भवदुक्तम् अङ्गीकुर्मः तथैव। तर्हि मम स्मरणं कथम् उपपादयितुं शक्यते? किं नाम पूर्वानुभूतं भ्रमे अनुभूतं रजतं स्मर्यते कालान्तरे, तेन किं? तर्हि स्मृत्युपपादनार्थं वृत्तिः अन्तःकरणवृत्तिः व्यावहारिकी वक्तव्या। एवं कुत्र अस्ति नियमः? स्मृत्युपपादनाय वृत्तिर्वक्तव्या तावदेव, अन्तःकरणवृत्तिरेव वक्तव्या इति कुत्र अस्ति? नास्ति। तर्हि द्वाभ्यां न वक्तव्यम्, एकेन उच्यतां, न श्रूयते। श्रीकृष्णः वदतु। आचार्यः एवं मम अन्तःकरणवृत्त्या एव स्मृत्युपपादनम् इति नास्ति। यतोहि सुषुप्तौ अन्तःकरणवृत्तिर्नास्ति, अविद्यावृत्तिरेव वर्तते। नास्ति, अवश्यं नास्ति भवतस्य। अकस्मात् तेन किमपि पृष्टं तावदेव, सर्वथा नास्ति। स्मृत्यु सा वृत्तिः प्रातिभासिकी खलु? का वृत्तिः? अविद्यावृत्तिः इत्युक्ते रजतज्ञानं यदस्ति तत् प्रातिभासिक अविद्यायाः परिणामः भवतु। नाम तेन सर्वांशेन बाध्यते। भवतु, तेन किं तावता किं? तर्हि बाध्यते चेत् अनन्तरं सूक्ष्मरूपेण तिष्ठति इति कथम्? तदर्थमुच्यते वा? तर्हि तत्र रजतविषयकस्मरणं कथम् उपपादनीयम् इत्युक्ते सुषुप्ति अत्र एवं प्रश्नः कर्तव्यः। तर्हि अविद्या स्मृत्युपपादनाय अविद्यावृत्तिर्न पर्याप्ता इति न वक्तव्यं, यतः सुषुप्तिकाले अविद्यावृत्तिरेव अस्ति। सुषुप्तिकाले अविद्यावृत्तिरेव अस्ति, ताम् अविद्यावृत्तिमादाय अतः बाध्यते इति न। बाध्यते इति नास्ति। सुषुप्तिकाले अविद्यावृत्तिरेव अस्ति, अविद्यावृत्तिस्तु स्मृत्युपपादनाय पर्याप्ता एव, परन्तु बाध्यते चेत् कथं? बाध्यमाना अविद्यावृत्तिः यत्र वर्तते तत्र कथम् इति प्रष्टव्यं। बाध्यमाना अविद्यावृत्तिः यत्र अस्ति तत्र कथम् इति प्रष्टव्यम्। एवं खलु? भ्रमस्थले इयम् अविद्यावृत्तिः इति कृत्वा स्मरणम् उपपादयितुं न शक्यते इति न, परन्तु सा स्वकारणीभूत अविद्यायाः उच्छेदरूपो बाधो जायते। तर्हि अविद्याकार्यस्य रजतस्य तदाकारवृत्तेश्च बाधो जायते, कथं तर्हि रजतस्मरणम्? एवं खलु प्रश्नः? तत्र उच्यते सिद्धिकारैः अयं प्रश्नः उत्थापितः अस्ति। अत्र रजतस्य स्मरणमेव नास्ति इति समाधानम् उक्तं। नावगम्यते खलु? रजतस्य स्मरणमेव नास्ति इत्युक्ते रजतस्य स्वातन्त्र्येण स्मरणं नास्ति। रजतं स्मरामि, भ्रमविषयीभूतं रजतमासीत् इत्येव स्मरणं। स्वातन्त्र्येण रजतस्य स्मरणम् उपपादनीयं चेदेव तत्र आयासः कर्तव्यः। प्रकृते तु स्वातन्त्र्येण रजतस्य स्मरणं नास्ति। अत्र अबाध्यमानोऽपि अंशः कश्चन अस्ति, बाध्यमानोऽपि अंशः कश्चन अस्ति। एतत् सर्वं प्रक्रियाविशेषेण वक्तव्या, तदा एव अवगम्यते। अत्र भ्रमस्थले रजतज्ञानं नाम किम् इति पृष्टे अविद्यावृत्त्युपहितं चैतन्यमिति वक्तव्यम्, अविद्यावृत्त्युपहितसाक्षी इति वक्तव्यम्। एवं खलु? तत्र अविद्यावृत्त्यंशस्तु बाध्यते, साक्षी न बाध्यते। तस्मात् किं भवति? अस्माकं भ्रमे बाध्यमाने रजतं यदा बाध्यते, रजतज्ञानमपि न बाध्यते वा इति पृष्टे रजतज्ञानं न बाध्यते इति वदामः। भ्रमे निवर्तमाने किं निवर्तते? किं बाध्यते? नेदं रजतम् इति ज्ञानेन, बाधकज्ञानेन रजतं बाध्यते, रजतज्ञानं बाध्यते वा इत्युक्ते न बाध्यते इति वदामः। रजतज्ञानं तु आसीदेव मम, परन्तु रजतं नासीत् इत्येव भ्रमनिवृत्तिकाले तथैव अनुभवः। एवञ्च अनेन इदमपि उपपादनीयमस्ति। तदुपपादनाय किं क्रियते इत्युक्ते इदं रजतम् इति भ्रमात्मकज्ञाने अंशद्वयमस्ति। बाध्यमान अंशः एकः, अबाध्यमानः अंशः एकः।
तत्र बाध्यमानः अंशः भवति वृत्त्यंशः, अबाध्यमानः अंशः भवति साक्ष्यंशः इति। तर्हि वृत्तिप्रतिफलितचैतन्यं न बाध्यते। तन्न बाध्यते, वृत्तिप्रतिफलितचैतन्यं न बाध्यते इति कृत्वा ब्रह्मज्ञानं तु आसीदेव इति उच्यते। ब्रह्मज्ञानं तु न बाध्यते इति। एवञ्च तत्कृताः तत्र संस्कारादयः यत्किञ्चित् उपपादनीयं तत्सर्वं तदादाय उपपाद्यते। अबाध्यमानः कश्चन अंशः तत्र अस्ति तावन्मात्रेण तदुपपादनीयमस्ति। अपि च एतेन पृष्ठरीत्या कुत्र सूक्ष्मरूपेण तिष्ठति इति वक्तव्यं खलु? किम् इदानीं संस्कारः तिष्ठति, संस्कारस्थित्यर्थं नाशो वक्तव्यः तावदेव। नाशस्य उपपादनाय नश्यत् विशिष्टरूपेण नाशं स्वीकुर्मः तावदेव। अविद्यावृत्त्युपहितसाक्षी नश्यति, अविद्यावृत्त्युपहितसाक्षी सूक्ष्मरूपेण तिष्ठति इति प्रक्रिया वक्तव्या तावदेव। साक्षिणी एव तिष्ठति। अविद्यावृत्त्युपहितसाक्षी न बाध्यते। अविद्यावृत्तिनाशेन यं शुद्धिः इति अधिष्ठानसाक्षात्कारे सति तस्याः प्रातिभासिकाविद्यायाः सर्वांशेन नाशो नास्ति, तथा न तिष्ठति इति वा? न तथा न। प्रातिभासिकाविद्यायाः सर्वांशेन नाशो वर्तते। प्रातिभासिकी या अविद्या सा सर्वात्मना नश्यत्येव, मूलोच्छेद एव। यतः अविद्यायाः सर्वात्मना नाशो नास्ति इति एका अवस्था नास्ति। अविद्यायाः नाशो नाम नाश एव। नो चेत् अभिभवपक्षः स्वीकर्तव्यः, तदानीं नाशो नास्ति। अभिभवः इति उच्यते, सोऽपि पक्षः अस्ति किल, तत्पक्षेण समाधानं वक्तुं शक्यते, क्लेशो नास्ति। तत्पक्षेण समाधानं वक्तुं कोऽपि क्लेशो नास्ति। नश्यति इति पक्षे समाधानं वक्तुमेव कश्चन क्लेशः। अविद्या नश्यति इत्युक्ते सर्वात्मना एव नाशः। संस्कारात्मना तिष्ठति इति वक्तुं न शक्यते। संस्कारात्मना तिष्ठति इत्युक्ते न नश्यति इत्येव। अविद्या संस्कारात्मना तिष्ठति इति कश्चन व्यवहारः अस्ति किल, तदानीं नाशो न वक्तव्यः। नाशश्चेत् सर्वात्मना एव नाशः विद्यायाः। कारणतादात्म्यस्थितिः इति एका अविद्यायाः विषये वर्णयितुं न शक्यते। अस्तु, एतद्विषये इदानीं प्रक्रियाविषये बहु आलोचनीयं। तद् अद्वैतसिद्धौ तत्र आगमबाधोद्धारप्रकरणमित्यस्ति। तदनन्तरम् एकं प्रकरणं वर्तते, असतः साधकत्वोपपत्तिः इत्येकं प्रकरणं। तस्मिन् प्रकरणे अस्मिन् विषये यावती प्रक्रिया वक्तव्या सा सर्वापि उक्ता। अत्र शङ्काविषयेण म्रियते इति इदमेव स्थलं स्वीकृत्य तत्र विषस्यापि प्रयोजकत्वं वक्तव्यम् इत्यपि उक्तं। विषस्यापि मरणं प्रति प्रयोजकत्वं कारणत्वं वा वक्तव्यं, कारणत्वमेव वक्तव्यमिति सिद्धिकारैः समर्थितं। ब्रह्मानन्दीये तु कारणत्वं यदि कथञ्चित् वक्तुं न शक्यते चेत् प्रयोजकत्वं वा वक्तव्यमेव इत्युक्तं। तत्र अयमपि एकः विषयः निरूपितः, किं बाधितस्य विषये स्मृतिर्न भवति इत्यपि निरूपितं। तदेव मया आरम्भे उक्तं, रजतं न स्मर्यते इत्युक्तं। बाधिते विषये स्मृतिरेव न भवति इत्युक्तं। तर्हि स्मृतिवत् किञ्चित् अनुभूयते, तत् कथं? तत् तस्य विषये उपपादनमस्ति, यत्नेन उपपादनं कृतमस्ति सिद्धिकारैः, सम्यक् उपपादितमस्ति। कथञ्चित् उपपादनं न, बाधिते विषये स्मृतिः इति यत्किञ्चित् अनुभूयते तस्य कथं प्रक्रिया इति। बाधितं न स्मर्तुं शक्यते इत्यस्ति एकः सिद्धान्तः कृतः। अस्तु, तत्र यदि अग्रे न वदामि इदानीं सः अन्यः प्रसङ्गः इति। अत्र समयोपि जातः इति भाति। एवञ्च शङ्काविषस्थले माध्वानां बहुविधाः प्रश्नाः सन्ति। शङ्काविषयेण म्रियते इति यद् भाष्यकारैरुक्तं तत्र तेषां तृप्तिर्नासीत्, तदर्थं दीर्घः विचारः तत्र अस्ति। यदा ज्ञानस्य प्रयोजकत्वं वक्तव्यं, इदं शङ्काविषमादाय न उक्तं। तत्र रज्जुसर्पभ्रमेण भयकम्पादिकं भवति इति उदाहरणमुच्यते खलु। तत्र सर्पज्ञानस्य भयहेतुत्वं वा ज्ञानविषयीभूतस्य सर्पस्य हेतुत्वं वा इति विचारः। तत्र ज्ञानस्य हेतुत्वम् इति पक्षो न स्वीकर्तव्यः, ज्ञानविषयीभूतस्य सर्पस्य हेतुत्वं वक्तव्यमिति समर्थनं सिद्धौ अस्ति। शङ्काविषादिनिमित्त मरणादिकार्योपलब्धेः इति
दृष्टान्तः एकः दत्तः। अस्तु अस्मिन् विषये योजने क्लेशो वर्तते चेत् त्यज्यताम्। स्वप्नदर्शनावस्थस्य तु कथम् इति तद् अग्रे उदाहरणं। स्वप्नदर्शनावस्थस्य च सर्पदंशन उदकस्नानादिकार्यदर्शनादिति। तत् कार्यमपि अनृतमेव खलु इति चेत् अत्र ब्रूमः यद्यपि स्वप्नदर्शनावस्थस्य सर्पदर्शन उदकस्नानादिकार्यम् अनृतं तथापि तद् अवगतिः सत्यमेव फलं प्रतिबुद्धस्यापि अबाध्यमानत्वात् इत्युक्तम्। इदानीं किञ्चित् अस्माभिः एतावत्पर्यन्तं यदुक्तं तद् विपरीतमुच्यमानमस्ति भाष्यकारैः इति प्रतीयते। इदानीम् अवगतेः फलं तत् इतिवत् प्रतिपाद्यमानं दृश्यते। अस्तु इदम् अद्य समयो जातः, अग्रे श्वः अनुवर्तनं कुर्मः। नाम इदानीं स्वप्नस्थले नाम स्वप्नदशायां दुःखम् अनुभूतं चेत् उत्थानानन्तरमपि कम्पनादिकं दृश्यते, तत्तु व्यावहारिकं। नाम प्रातिभासिकेन स्वप्नदर्शनेन व्यावहारिकं कार्यं दृश्यते। तद् वक्तव्यं, द्वेधा योजयितुं शक्यते। सः दृष्टान्तः स्वप्नकाले स्वसमसत्ताक अर्थक्रियाकारित्वं वक्तुं शक्यते। अस्माकं व्यावहारिकपदार्थानां समसत्ताक अर्थक्रियाकारित्वमेव वक्तव्यं। विषमसत्ताक अधिकसत्ताक अर्थक्रियाकारित्वं वक्तुं यदि दृष्टान्तः अपेक्षते तदा एव क्लेशः कश्चन यत्नः कर्तव्यः, नो चेत् क्लेशः एव नास्ति। प्रकृते वेदान्तवाक्यं वर्तते, दार्ष्टान्तिकं तु तदेव खलु। वेदान्तवाक्यं वर्तते, तस्य का सत्ता? व्यावहारिकसत्ता। तेन किं कार्यं कर्तव्यं? पारमार्थिकब्रह्मात्मैकत्वविज्ञानं जननीयं। तत्र पारमार्थिकत्वं कस्य? विज्ञानस्य अस्ति वा? नास्ति। पारमार्थिकं ब्रह्मात्मैकत्वं तावदेव। पारमार्थिकं यद् ब्रह्म तस्य विषये यत् विज्ञानं जननीयं। विज्ञानं तु व्यावहारिकसत्ताकं खलु। तर्हि व्यावहारिकसत्तावतः वेदवाक्यस्य व्यावहारिकसत्तावत् कार्यजनकत्वमेव वक्तव्यं, न कोऽपि क्लेशः इति सुलभतया अग्रे गन्तव्यं। तावदेव। तथापि किञ्चित् प्रकारान्तरेण यत्नः क्रियमाणः दृश्यते। अस्तु, पश्यामः। ओम ओम तन्नो मित्रः शं वरुणः शं नो बृहस्पतिः, मा तन्नो इन्द्रो बृहस्पतिः, तन्नो